उपासते तया मामज्ञमेदयाग्ने मेधाविनं कुरु स्वाहा। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुवा स्वाहा। ॐ अग्नेन यसुपताराय अस्मान् विश्वानि देव वयुनानि विद्वान् ययोग्यस्मज्जुहुरानमेन भो इष्टां तेन मुक्तिं विधेम स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनात् मृत्युर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनात् मृत्युर्मुक्षीयमामृतात् स्वाहा। ॐ पृथिवी शान्तिरन्तरिक्षं शान्तिर्द्यौ शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे मे देवा शान्ति सर्वे मे देवा शान्ति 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 शान्तिः ताभिः शान्तिभिः सर्वशान्तिभिः शमया मोहं यदिह घोरं यदिह क्रूरं यदिह पापं तच्चान्तं तच्छिवं सर्वमेव शमस्तु न स्वाहा। ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्वाहा। ॐ ब्राह्मण ब्राह्मणो ब्रह्मवर्चसे जायताम् आराष्ट्रे राजन्यः शौरैषव्योतिव्याधि महारथो जायताम् दोग्रीदेनुरोडा नडुवान् आशुः शक्तिः पुरन्दिर्योषा विष्णुरतेष्टाः सवेयो युवास्य यजमानस्य वीरो जायताम् निकामे निकामे नः पर्जन्यो वर्षतु फलवत्यो नोषधयः पश्यन्ताम् योगक्षेमो नः कल्पताम् स्वाहा। यद्वान्यो न मिहाकरम् अभीष्टस्विष्टकृतविद्यात् सर्वं स्विष्टं सुहृतं करोतु मे अग्नये स्विष्टकृते सुहृतहुते सर्वप्रायश्चित्ताहुतेन कामानां समर्दयित्रे सर्वानः कामान् समर्दय स्वाहा। इदमग्नये स्विष्टकृते ॐ स्वाहा। इदं प्रजापतये इदं नमः ॐ सर्वं वै पूर्णं स्वाहा। ॐ सर्वं वै पूर्णं स्वाहा। ॐ सर्वं वै पूर्णं स्वाहा।